स्वाध्यायः परमं तपः। नमो नमः। भाषाप्रवेशपुस्तकस्य द्वितीयभागस्य 12 पाठे अहं डॉक्टर जानकीशरण आचार्यः भवतां हार्दं स्वागतं करोमि। प्रियछात्राः, अद्य वयम् एतस्मिन् 12 पाठे एकः पापानि कुरुते इति पाठे चित् चन् इति प्रयोगविषये पठामः। यूयम् एतां कथाम् उच्चैः पठत अवगच्छत च। कस्मिंश्चित् ग्रामे कश्चन आश्रमः आसीत्। तत्र कश्चन गुरुः निवसति। तस्य 10 शिष्याः आसन्। आश्रमसमीपे एव काचित् नदी प्रवहति स्म। कदाचित् गुरुः कैश्चित् शिष्यैः सह नौकया कञ्चित् देशं प्रति प्रस्थितवान् आसीत्। गमनसमये एते पुरतः कुतश्चित् आगच्छन्तीं काञ्चित् नौकां दृष्टवन्तः। तस्यां नौकायां बहवः जनाः आसन्। यदा एते दृष्टवन्तः तदा एव सा नौका अकस्मात् काञ्चित् शिलां घट्टयित्वा भग्ना अभवत्। नौकायां स्थिताः सर्वे नद्याम् अपतन्। केचन मृताः, अन्ये केचन कथञ्चित् रक्षां प्राप्तवन्तः च। तद्दृश्यं दृष्ट्वा गुरुः शिष्यान् उक्तवान्, नौकायां कश्चन दुष्टः आसीत्। तस्य एकस्य कारणतः एषा दुर्घटना सम्भूता। निर्भाग्याः केचन मृत्युमुखं प्रविष्टवन्तः, अन्ये केचन मृतप्रायाश्च सञ्जाताः इति। गुरोः वचनं श्रुत्वा सर्वे शिष्याः आश्चर्येण तं पृष्टवन्तः, गुरो, तेषु कश्चित् दुष्टः स्यात् नाम, परन्तु एकस्य दुष्टस्य कारणेन निरपराधैः अन्यैः अपि मरणं प्राप्तव्यम्। इत्येतद् कथं समीचीनं भवेत् इति। गुरुः किञ्चिदपि न उक्तवान्। स्वल्पसमयानन्तरं ते अन्यत् तीरं प्राप्तवन्तः। सर्वे अग्रे गच्छन्तः आसन्। तदा केनचित् शिष्येण सिकतासु निमग्नः कश्चन शङ्खः दृष्टः। सः कथञ्चित् तं गृहीत्वा इतस्ततः भ्रामितवान्। शङ्खस्य अन्तः काश्चन पिपीलिकाः आसन्। तासु काचित् पिपीलिका तस्य हस्तम् अदशत्। तदा सः शिष्यः तीव्रवेदनाम् अनुभूय क्रोधेन तं शङ्खं नद्यां क्षिप्तवान्। सर्वाः पिपीलिकाः मृताः अभवन्। तदा गुरुः शिष्यान् उक्तवान्, भोः शिष्याः, पश्यन्तु, काचित् पिपीलिका एतम् अदशत्, किन्तु तस्याः कारणतः सर्वाः अपि पिपीलिकाः एतेन जले पातिताः। एवमेव एकः दुष्टः भवति चेदपि तस्य प्रभावः तं परितः स्थितानां निरपराधानां सज्जनानाम् उपरि अपि भवति इति। गुरोः वचनं श्रुत्वा सर्वे विस्मिताः अभवन्। प्रियछात्राः, भवन्तः एतस्यां कथायां कतिपयान् शब्दान् दृष्टवन्तः, ये शब्दाः स्थूलाक्षरैः मुद्रिताः सन्ति, यथा कस्मिंश्चित्, कश्चन, कश्चन, काचित्। अत्र अस्माभिः एतस्मिन् पाठे चित् चन् इति प्रयोगविषये एतस्याः कथायाः आधारेण ज्ञातमस्ति। किम् इति शब्दः प्रश्नार्थकः भवति। तस्य रूपैः सह यदा वयं चित् चन् इति योजनं कुर्मः तदा तेन शब्देन अनिश्चितार्थकत्वं सिद्ध्यति। यथा काचित् गच्छति, अत्र का गच्छति इति निश्चयः नास्ति। अतः कथायाः आरम्भे अपि कस्मिंश्चित् ग्रामे कश्चन आश्रमः आसीत्। कस्मिन् ग्रामे इति निश्चयः नास्ति, किन्तु कस्मिंश्चित् ग्रामे कश्चन आश्रमः,
कः आश्रमः इति निश्चयः नास्ति। अतः कस्मिंश्चित् कश्चन इत्यत्र चित् चन् इति शब्दानां प्रयोगः वर्तते। यथा कस्मिंश्चित् इत्यत्र चित् इति शब्दस्य प्रयोगः, कश्चन इत्यत्र चन् इति शब्दस्य प्रयोगः वर्तते। इदानीम् एतां कथां पठित्वा वयम् एतस्यां कथायां येषु शब्देषु चित् चन् प्रयोगः वर्तते तेषां शब्दानाम् अत्र अभ्यासं कुर्मः। अतः अस्माकमत्र प्रथमः अभ्यासः वर्तते। एतस्मिन् प्रथमे अभ्यासे यूयम् एतस्मिन् पाठे स्थूलाक्षरैः मुद्रितान् शब्दान् चित्वा अधः लिखत। यथा कस्मिंश्चित्, कश्चन, कश्चन, काचित्, कदाचित्, कैश्चित्, कञ्चित्, कुतश्चित्, काञ्चित्, काञ्चित्, केचन, केचन, कथञ्चित्, कश्चन, केचन, केचन, कश्चित्, किञ्चिदपि, केनचित्, कश्चन, कथञ्चित्, काश्चन, काचित्, काचित्। एते शब्दाः स्थूलाक्षरैः मुद्रिताः सन्ति। एतेषु शब्देषु चित् चन् इति प्रयोगः कृतः वर्तते। एते सर्वेपि शब्दाः अनिश्चितार्थकाः सन्ति। अत्र अस्माभिः एतद् अवधेयं यत् किम् इति शब्दः प्रश्नार्थकः वर्तते। यथा तव हस्ते किम् अस्ति, तर्हि किम् इति शब्दः प्रश्नार्थकः वर्तते। यदा किम् इति शब्दस्य रूपैः सह चित् चन् योजनेन अनिश्चितार्थकत्वं सिद्ध्यति। उदाहरणेन पश्यामः, काचित् गच्छति। यथा का गच्छति इति प्रश्नः वर्तते, तर्हि उत्तरे वक्तुं शक्यते काचित् गच्छति। का इति प्रश्नार्थक शब्दस्य अनन्तरं चित् इति प्रयोगस्य तत्र योजनं कृतं, तदा काचित् इति रूपम् आगतं। तर्हि काचित् गच्छति। अत्र का गच्छति इति निश्चयः नास्ति। एवमेव कश्चन अभिनयति। तर्हि प्रश्नः अत्र एवं भवति, कः अभिनयति। तर्हि कः इति शब्दः प्रश्नार्थकः शब्दः वर्तते। तर्हि कश्चन अभिनयति नाम अत्र कः अभिनयति इति निश्चयः नास्ति। कश्चन जनः अभिनयं करोति इति तु ज्ञायते, किन्तु कः अभिनयति इति निश्चयः नास्ति। तर्हि वयं तत्र कः इति प्रश्नार्थक शब्दस्य अनन्तरं चन् इति शब्दस्य प्रयोगं कृतवन्तः। कश्चन अभिनयति। एवमेव शिशिरः केनचित् सह क्रीडति। अत्र केन सह क्रीडति इति निश्चयः नास्ति। एतादृशः अर्थः अनिश्चितार्थः इति उच्यते। इदानीम् एतेषां शब्दानां रूपाणि पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे च भिन्नभिन्नरूपाणि भवन्ति। कथं तानि रूपाणि भवन्ति तद्वयं पश्यामः। यथा पुल्लिङ्गे सप्तसु विभक्तिषु कः इति प्रश्नवाचकः शब्दः वर्तते। तत्र यदा वयं चित् इति प्रत्ययस्य प्रयोगं कुर्मः तदा प्रथमा विभक्तौ कश्चित् इति रूपं भवति। तथा एतेषां रूपाणि एवं भवन्ति, कश्चित्, कौचित्, केचित्, कञ्चित्, कौचित्, कांश्चित्, केनचित्, काभ्याञ्चित्, कैश्चित्, कस्मैचित्, काभ्याञ्चित्, केभ्यश्चित्, कस्माच्चित्, काभ्याञ्चित्, केभ्यश्चित्, कस्यचित्, कयोश्चित्, केषाञ्चित्, कस्मिंश्चित्, कयोश्चित्, केषुचित्। एवं रूपेण कः इति प्रश्नवाचक शब्दस्य अनन्तरं चित् इति प्रयोगेन कश्चित् इति रूपं सिद्धं भवति।
तस्य रूपाणि अस्माभिः पुल्लिङ्गे प्रथमा विभक्तेः आरभ्य सप्तमीं विभक्तिं यावत् कथं भवन्ति तानि रूपाणि वयमत्र इदानीं पठितवन्तः। इदानीं पुल्लिङ्गरूपाणि दृष्ट्वा इदानीं वयं नपुंसकलिङ्गे कथं रूपाणि भवन्ति, स्त्रीलिङ्गे च कथं रूपाणि भवन्ति तदपि वयं पश्यामः। मित्राणि, अत्र एवमस्ति, एतस्य शब्दस्य पुल्लिङ्गे यानि रूपाणि भवन्ति, नपुंसकलिङ्गे अपि प्रथमा विभक्तो द्वितीया विभक्तो रूपाणि भिन्नानि भवन्ति। ततः परं तृतीया विभक्तेः आरभ्य सप्तमीं विभक्तिं यावत् नपुंसकलिङ्गे अपि पुल्लिङ्गवत् रूपाणि भवन्ति। यथा नपुंसकलिङ्गे वयं पश्यामः किञ्चित्, केचित्, कानिचित्। द्वितीया विभक्तो किञ्चित्, केचित्, कानिचित्। ततः परं तृतीया विभक्तेः आरभ्य सप्तमीं विभक्तिं यावत् पुल्लिङ्गवत् रूपाणि भवन्ति। यथा केनचित्, काभ्याञ्चित्, कैश्चित्, कस्मैचित्, काभ्याञ्चित्, केभ्यश्चित्, कस्माच्चित्, काभ्याञ्चित्, केभ्यश्चित्, कस्यचित्, कयोश्चित्, केषाञ्चित्, कस्मिंश्चित्, कयोश्चित्, केषुचित्। एवं रूपेण नपुंसकलिङ्गे इमानि रूपाणि भवन्ति। इदानीं पश्यामः स्त्रीलिङ्गे एतानि रूपाणि कथं भवन्ति। तर्हि स्त्रीलिङ्गे एकवचने, द्विवचने, बहुवचने च क्रमशः एतानि रूपाणि पश्यामः। काचित्, केचित्, काश्चित्, काञ्चित्, केचित्, काश्चित्, कयाचित्, काभ्याञ्चित्, काभिश्चित्, कस्यैचित्, काभ्याञ्चित्, काभ्यश्चित्, कस्याश्चित्, काभ्याञ्चित्, काभ्यश्चित्, कस्याश्चित्, कयोश्चित्, कासाञ्चित्, कस्याञ्चित्, कयोश्चित्, कासुचित्। एवं रूपेण एतानि रूपाणि स्त्रीलिङ्गे भवन्ति। अत्र भवन्तः पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे च दृष्टवन्तः यत् किम् इति प्रश्नार्थकशब्दस्य अग्रे यदा चित् इति पदस्य प्रयोगः क्रियते तदा एतानि रूपाणि भवन्ति। यथा पुल्लिङ्गे कः, कौ, के इति प्रथमा विभक्तो रूपाणि भवन्ति। तर्हि कः इति पदस्य अग्रे यदा चित् इति पदस्य योजनं कुर्मः तर्हि कश्चित् इति रूपं भवति। कौ इति पदस्य अग्रे यदा चित् इति पदस्य योजनं कुर्मः तर्हि कौचित्। एवमेव के इति पदस्य अग्रे चित् इति पदस्य योजनं कुर्मः तर्हि केचित् इति रूपं भवति। एवमेव नपुंसकलिङ्गे, स्त्रीलिङ्गे अपि यथा का, के, का नाम का बालिका गच्छति, के बालिके गच्छतः, काः बालिकाः गच्छन्ति। एवं यथा प्रश्नवाक्यानि भवन्ति तर्हि अत्र चित् इति पदस्य प्रयोगं यदा कुर्मः तर्हि काचित् बालिका गच्छति, केचित् बालिके गच्छतः, काश्चित् बालिकाः गच्छन्ति। एवं रूपेण किम् इति प्रश्नार्थकशब्दस्य अग्रे चित् इति योजनेन यत् रूपं निर्मितं भवति तद्रूपम् अनिश्चितार्थत्वं बोधयति। अत्र अस्माभिः एतद् अवधेयं वर्तते यत् कश्चित्, काचित्, किञ्चित् इत्यादयः सर्वेपि शब्दाः विशेषणत्वेन उपयुज्यन्ते। अतः ते सर्वे विशेष्यस्य लिङ्गं, वचनं, विभक्तिं च अनुसरन्ति। उदाहरणेन पश्यामः यथा सः कश्चित् बालकः। अत्र कश्चित् इति पदस्य कश्चित् इति यत् पदं वर्तते तत् पदं विशेषणत्वेन उपयुक्तं वर्तते। तर्हि एतस्य विशेषणस्य विशेष्यं वर्तते बालकः इति पदं। तर्हि बालकः इति पदे यद् लिङ्गं वर्तते, यद् वचनं वर्तते, या च विभक्तिः वर्तते तदेव लिङ्गं, तदेव वचनं, तदेव विभक्तिः एतस्मिन् कश्चित् इति पदे अपि वर्तते। अतः सः कश्चित् बालकः। काचित् महिला गच्छति।
अत्रापि काचित् महिला, अत्रापि समानमेव लिङ्गं वचनं विभक्तिः वर्तते। एवमेव तत्र किञ्चित् पुस्तकम् अस्ति, अत्रापि पुस्तकम्, अत्र यद् लिङ्गं वर्तते नपुंसकलिङ्गं वर्तते, एकवचनं वर्तते, प्रथमा विभक्तिः वर्तते, तर्हि किञ्चित् इत्यत्रापि नपुंसकलिङ्गं वर्तते, एकवचनं वर्तते, प्रथमा विभक्तिः वर्तते। एवं रूपेण कश्चित्, काचित्, किञ्चित् एते सर्वेपि शब्दाः विशेषणत्वेन प्रयुक्ताः भवन्ति। इतोपि अग्रे पठामः। यः कश्चित् अतिथिः आगतवान्, गुरुः कांश्चित् छात्रान् पाठयन् अस्ति, वृद्धः केनचित् दण्डेन चलति, माता कस्मैचित् भिक्षुकाय भोजनं दत्तवती, मम भगिनी कयाचित् सख्या सह महाविद्यालयं गतवती, कस्माच्चित् आपणात् वस्तूनि आनीतानि, कस्मिंश्चित् वित्तकोशे सः उद्योगी अस्ति। एवं रूपेण वयम् अत्र एतस्मिन् प्रथमे अभ्यासे दृष्टवन्तः यत् किम् इति प्रश्नार्थकशब्दस्य अग्रे यदा चित् अथवा चन् योजनेन यद्रूपं भवति तद्रूपम् अनिश्चितार्थं बोधयति। अनन्तरं कश्चित्, काचित्, किञ्चित् इत्यादयः सर्वेपि शब्दाः विशेषणत्वेन प्रयुक्ताः भवन्ति। अतः एतेषां शब्दानां यद् लिङ्गं वचनं विभक्तिः या वर्तते तत्सर्वं विशेष्यस्य अनुसारेण भवति। इदानीं द्वितीयम् अभ्यासं वयं कुर्मः। एतस्मिन् अभ्यासे यूयं मञ्जूषातः उचितं शब्दं चित्वा रिक्तस्थानानि पूरयत। अतः मञ्जूषायां कतिपयशब्दाः लिखिताः सन्ति, यथा कयाचित्, कयोश्चित्, केषाञ्चित्, कस्माच्चित्, केषुचित्, कञ्चित्, कानिचित्, केभ्यश्चित्, कस्याश्चित्, काञ्चित्। ततः परं 10 वाक्यानि लिखितानि सन्ति। एतेषु वाक्येषु रिक्तस्थानानि सन्ति। अतः मञ्जूषायां ये शब्दाः सन्ति तेषु शब्देषु कः शब्दः कुत्र अस्माभिः पूरणीयः वर्तते तस्य शब्दस्य पूर्तिः कर्तव्या वर्तते। एकेन उदाहरणेन पश्यामः, यथा तात काञ्चित् कथां कथयतु। तर्हि कथा इत्यत्र कथा इति शब्दः स्त्रीलिङ्गे वर्तते, तत्र एकवचनं वर्तते, अपि च द्वितीया विभक्तिः वर्तते। तर्हि किम् इति शब्दस्य स्त्रीलिङ्गे एकवचने द्वितीया विभक्तौ किं रूपं भवति? काम, है ना? काम कथां वदति अथवा काम कथां कथयति। तर्हि काम इति प्रश्नार्थक शब्दस्य परं यदा चित् इति पदस्य प्रयोगः क्रियते तदा काञ्चित् इति रूपं भवति। अतः अस्माकम् उदाहरणं भवति तात काञ्चित् कथां कथयतु। एवमेव अग्रे पश्यामः, भोः कञ्चित् सेवकं कृपया प्रेषयतु। तृतीयम् उदाहरणमस्ति, कस्याश्चित् महिलायाः स्यूतः एषः। चतुर्थं वाक्यमस्ति, कयाचित् वर्णलेखन्या चित्रं रचितम्। पञ्चमम् उदाहरणमस्ति, एतानि फलानि केभ्यश्चित् वृक्षेभ्यः पतितानि। षष्ठम् उदाहरणमस्ति, कयोश्चित् बालकयोः दुर्लालित्यं वर्तते। सप्तमं वाक्यमस्ति, केषाञ्चित् धनिकानां पुत्राः अविनीताः भवन्ति। अग्रिमम् उदाहरणमस्ति, कस्माश्चित् यानात् सः अवतीर्णः। उपान्तिमम् उदाहरणमस्ति, केषुचित् गृहेषु विद्युत् नास्ति। अन्तिमं दशमम् उदाहरणमस्ति, अद्य मम कानिचित् मित्राणि गृहम् आगच्छन्ति। मित्राणि अत्र भवन्तः काञ्चित् कथां, कञ्चित् सेवकं,
कस्याश्चित् महिलायाः कयाचित् वर्णलेखन्या केभ्यश्चित् वृक्षेभ्यः कयोश्चित् बालकयोः केषाञ्चित् धनिकानां कस्माच्चित् यानात् केषुचित् ग्रहेषु कानिचित् मित्राणि। एवं रूपेण प्रश्नवाचक शब्दस्य परं चित् इति पदस्य उपयोगेन यद्रूपं निर्मितमस्ति तद्रूपं विशेषणत्वेन अत्र प्रयुक्तं वर्तते। अनन्तरम् एतद्रूपम् अनिश्चितस्य अर्थस्य बोधनं कारयति। इदानीं वयम् एकेन सुभाषितमाध्यमेनपि अत्र एतादृशशब्दानां विषये ज्ञास्यामः आदौ। अतः अस्माकम् इदानीं तृतीयः अभ्यासः। यूयम् एतै सुभाषिते उच्चैः पठत। अत्र सुभाषितद्वयं दत्तमस्ति। न कश्चित् कस्यचिन्मित्रं न कश्चित् कस्यचिद् रिपुः कारणेन हि जायन्ते मित्राणि रिपवस्तथा। एतस्मिन् सुभाषिते अस्माकं व्यवहारेण एव अस्माकं मित्राणि भवन्ति अथवा शत्रवः वा भवन्ति। तत्र अन्यत् किमपि कारणं न भवति। अतः एतस्मिन् सुभाषिते पश्यन्तु भवन्तः, कश्चित्, कस्यचिन्, कश्चित्, कश्चिद्, एतानि यानि पदानि आगतानि वर्तन्ते, एतानि पदानि चित् चन् प्रयोगयुतानि पदानि सन्ति। अतः सुभाषितम् एवं वदति, न कश्चित् कस्यचिन्मित्रं, नाम लोके कोऽपि जनः सहजतया अन्यस्य कस्यचित् मित्रं न भवति, शत्रुः अपि न भवति। न कश्चित् कस्यचित् रिपुः, रिपुः इत्युक्ते शत्रुः। लोके सामान्यतया कश्चन जनः अन्यस्य जनस्य मित्रमपि न भवति, न वा शत्रुः भवति। किमपि तत्र कारणं भवति। अतः कारणेन हि जायन्ते मित्राणि रिपवस्तथा। किमपि कारणमस्ति चेदेव जनाः मित्राणि शत्रवः वा भवन्ति। अथवा कारणं नाम अस्माकं व्यवहारः, व्यवहारेण एव अस्माकं व्यवहारेण एव मित्राणि अपि भवन्ति, शत्रवः अपि भवन्ति। इदानीं द्वितीयं सुभाषितं वयं पठामः। केचिदज्ञानतो नष्टाः केचित् नष्टाः प्रमादतः केचित् ज्ञानावलेपेन केचित् नष्टेस्तु नाशिताः। एतस्मिन् सुभाषिते अपि कतिपय तादृशाः शब्दाः प्रयुक्ताः वर्तन्ते यत्र चित् चन् इति पदस्य प्रयोगः वर्तते। यथा केचिद् अज्ञानतो नष्टाः, लोके केचन अज्ञानेन नष्टाः भवन्ति, ते किमपि न जानन्ति, अतः तेषां नाशः भवति। केचिन्नष्टाः प्रमादतः, केचन जनाः जानन्ति किन्तु प्रमादं कुर्वन्ति, आलस्यं कुर्वन्ति, अतः तेषां नाशः भवति। अतः अन्ये केचन प्रमादकारणेन नष्टाः भवन्ति। केचित् ज्ञानावलेपेन, किन्तु केचन अहं सर्वं जानामि इति तेषां गर्वः भवति, अहङ्कारः भवति। अतः पुनः केचन अहं जानामि इति गर्वेण नष्टाः भवन्ति। केचित् नष्टेस्तु नाशिताः, एवं नष्टाः जनाः अन्यान् कांश्चित् नाशयन्ति अपि, नाम ते स्वयं तु नष्टाः भवन्ति एव, अन्यान् कांश्चित् अपि जनान् नाशयन्ति, अतः ते एतैः नाशिताः भवन्ति। एवं रूपेण एतस्मिन् तृतीये अभ्यासे वयं सुभाषितद्वयमाध्यमेन चित् चन् इति प्रयोगविषये पठितवन्तः। अत्र अस्माभिः एतद् अवधेयमस्ति यत् चित् चन् इत्येतयोः अर्थभेदः कोऽपि नास्ति। नाम चित् चन् इति पदद्वारा यस्य शब्दस्य निर्माणं भवति तस्य शब्दस्य अर्थः समानः भवति। यथा कश्चित् बालकः गच्छति अथवा कश्चन बालकः गच्छति इत्येतयोः वाक्ययोः अर्थः समानः वर्तते। एवमेव अन्यत्रापि एवमेव भवति। यथा आपणतः कानिचित् पत्राणि आनयामि अथवा आपणतः कानिचन पत्राणि आनयामि। अत्र कानिचित् कानिचन
एतयोः अर्थः समानः वर्तते। एवमेव द्वितीयम् उदाहरणं पश्यामः। केषुचित् नगरेषु जलाभावः अस्ति, केषुचन नगरेषु जलाभावः अस्ति। अत्रापि केषुचित् केषुचन इति इत्येतयोः वाक्ययोः इत्येतयोः शब्दयोः अर्थः समानः अस्ति। इतोपि एकम् उदाहरणं पश्यामः। परिश्रमिणः केचित् एव उत्तीर्णाः भवन्ति, परिश्रमिणः केचन एव उत्तीर्णाः भवन्ति। अत्रापि वाक्ये केचित् केचन इति पदद्वयस्यापि समानः अर्थः वर्तते इति अस्माभिः अत्र अवधेयमस्ति। अतः उभयोर्मध्ये चित् चन इत्येतयोर्मध्ये अर्थभेदः नास्ति, अस्माभिः प्रयोगः कर्तुं शक्यते। इदानीं प्रियछात्राः आगच्छन्तु, वयं चतुर्थम् अभ्यासं पठामः। एतस्मिन् अभ्यासे यूयं कोष्ठकस्थानां शब्दानां साहाय्येन उदाहरणानुगुणं वाक्यानि योजयत। एकत्र वामभागे कतिपय शब्दाः लिखिताः सन्ति, यथा काशाञ्चित्, कस्याञ्चित्, कानिचित्, कश्चित्, कासुचित्, केचित्, केचन, केषुचित्, केनचित्, केचित् एते शब्दाः लिखिताः सन्ति। दक्षिणभागे पुनः वाक्यानि लिखितानि सन्ति, यथा फलानि पक्वानि सन्ति। तर्हि फलानि पक्वानि सन्ति इत्यत्र अस्माभिः एतद् यद् उदाहरणं वर्तते, एतस्य उदाहरणस्य अनुसारेण, एतस्य उदाहरणस्य साहाय्येन वामभागे कोष्ठके ये शब्दाः सन्ति तेषु शब्देषु यः शब्दः उपयुक्तस्य शब्दस्य अत्र अग्रे योजनं करणीयमस्ति। यथा कानिचित् फलानि पक्वानि सन्ति। एवमेव पुस्तकेषु वेदमन्त्राः सन्ति, तर्हि कस्यांश्चित् पुस्तकेषु, तर्हि शब्द कस्यांश्चित् पुस्तकेषु वेदमन्त्राः सन्ति इति तु न भवितुमर्हति। अतः वयं किं कुर्मः, तत्र यः पुस्तकेषु इति विशेष्यपदस्य कृते यत् विशेषणम् उपयुक्तं वर्तते, नाम समानवचनं, समानलिङ्गं, समाना च विभक्तिः यस्मिन् वाक्ये यस्मिन् पदे वर्तते तस्य पदस्य वयमत्र प्रयोगं कुर्मः। अतः केषुचित् पुस्तकेषु वेदमन्त्राः सन्ति। एवमेव नटः शाटिकां धृत्वा नटति। कश्चन नटः वर्तते, तर्हि कश्चन नटः अथवा कश्चित् नटः शाटिकां धृत्वा नटति। अग्रिमं वाक्यं वर्तते, गायिकानां स्वरः मधुरः वर्तते। तर्हि गायिकानां एतस्य शब्दस्य आधारेण अस्माभिः शब्दस्य चयनं करणीयमस्ति उपयुक्तस्य। तर्हि कासाञ्चित् गायिकानां स्वरः मधुरः वर्तते। यतोहि गायिका इति स्त्रीलिङ्गे शब्दः वर्तते, अनन्तरं बहुवचने रूपमस्ति षष्ठी विभक्तो। तर्हि कासाञ्चित् गायिकानां स्वरः मधुरः वर्तते। अग्रिमम् उदाहरणं, यानेन भवान् गन्तुं शक्नोति। तर्हि केनचित् यानेन भवान् गन्तुं शक्नोति। अग्रिमं वाक्यं, कथायां चाणक्यस्य राष्ट्रभक्तिः दृश्यते। तर्हि कस्यांश्चित् कथायां चाणक्यस्य राष्ट्रभक्तिः दृश्यते। अग्रिमं, संस्कृतपत्रिकासु सरलसंस्कृतं वर्तते। तर्हि पत्रिकासु इत्युक्ते कासुचित् संस्कृतपत्रिकासु सरलसंस्कृतं वर्तते। एवमेव अतिथयः विमानेन आगताः। तर्हि केचित् अतिथयः विमानेन आगताः। अग्रिमं वाक्यं पश्यामः, नर्तक्यौ नृत्यतः। इत्युक्ते नर्तक्यौ द्विवचनं वर्तते, तर्हि केचित् नर्तक्यौ नृत्यतः। अन्तिमं वाक्यं पश्यामः, बालकाः बहु परिश्रमं कृत्वा लक्ष्यं प्राप्नुवन्ति। तर्हि बालकाः इति पुल्लिङ्गे प्रथमाविभक्तौ बहुवचनं, तर्हि केचन बालकाः बहु परिश्रमं कृत्वा लक्ष्यं प्राप्नुवन्ति। एवं रूपेण अत्र अस्माभिः एषः अभ्यासः पठितः।
अत्र अवधेयमस्ति किं शब्दस्य रूपैः सह यथा तथैव कुत्र कति कदा कुतः कथम् इत्येतैः प्रश्नवाचकैः सह अपि चित् चन् योजयितुं शक्यते। तदा तेषामपि शब्दानाम् अनिश्चयार्थकत्वमेव सिद्ध्यति। यथा सः जङ्गमदूरवाणीं कुत्रचित् पातितवान्। कुत्र पातितवान् न ज्ञायते, कुत्र पातितवान् इति, किन्तु कुत्रचित् पातितवान् सः, नाम अत्र कुत्रचित् पातितवान् अनिश्चितस्थाने सः पातितवान्। कस्मिन् स्थाने सः पातितवान् तस्य स्थानस्य ज्ञानं न भवति। अथवा बाल्ये अहं कदाचित् हरिद्वारं गतवान्। बाल्ये अहं कदाचित् हरिद्वारं गतवान्। तर्हि कदाचित् नाम कदा गतवान् इति स्मरणे नास्ति। अष्टमे वर्षे गतवान् वा दशमे वर्षे गतवान् इति निश्चयः नास्ति, कस्मिन् दिनाङ्के गतवान् निश्चयः नास्ति, किन्तु अहं गतवान्। तर्हि कदा इति प्रश्नवाचकशब्दस्य अग्रे अपि चित् इति प्रयोगद्वारा कदाचित् रूपं सिद्धं भवति। तद्रूपम् अपि अनिश्चयस्य अर्थस्य बोधनं कारयति। अग्रे जीवने कष्टानि भवन्त्येव, कथञ्चित् स्वकार्यं समाजकार्यं च साधनीयं। कथञ्चित् स्वकार्यं समाजकार्यं च साधनीयं। कथञ्चित् इत्युक्ते कथं साधनीयं न ज्ञायते, किन्तु कथञ्चित् साधनीयं। गृहे मूषकबाहुल्यात् मम कतिचित् पुस्तकानि नष्टानि। अतः अत्रापि कति इति प्रश्नवाचकः शब्दः वर्तते। तेन शब्देन सह चित् इति योजनेन कतिचित् इति रूपम् आगतम्। अनिश्चयार्थकत्वं सिद्ध्यति अत्रापि। अन्तिमम् उदाहरणं पश्यामः। कुतश्चित् वार्ता श्रुता मया, कुतः इति न स्मरामि। एवं रूपेण अत्र अस्माभिः अवधेयं यत् किं शब्दस्य रूपैः सह कुत्र कति कदा कुतः कथम् इत्येतैः प्रश्नवाचकैः सह अपि चित् अथवा चन् योजयितुं शक्यते। इदानीं वयम् अग्रिमम् अभ्यासं वयमत्र पठामः। अग्रिमे अभ्यासे वयं कोष्ठकस्य सहायेन अनेकानि वाक्यानि रचयामः। यथा अत्र कतिपयकोष्ठकाः दत्ताः सन्ति। यथा उमा अहम् इति एकस्मिन् कोष्ठके, अपरस्मिन् कोष्ठके कञ्चित् कञ्चन काश्चित् काचन कानिचित् कानिचन काञ्चित् काश्चन किञ्चित् किञ्चन कांश्चित् कांश्चन एते शब्दाः लिखिताः सन्ति। अग्रिमे कोष्ठके पुस्तकानि, ग्रन्थान्, पत्रिकाः, श्लोकं, कवितां, काव्यम् एते शब्दाः लिखिताः सन्ति। अन्तिमे कोष्ठके क्रियापदद्वयं लिखितमस्ति, अपठत् अपठम् इति। नाम उमा अपठत्, अहम् अपठम्। एवं रूपेण कर्तृपदस्य क्रियापदस्य योजनं करणीयं वर्तते। मध्ये कोष्ठके यत् कञ्चित् वा कञ्चन इति शब्दाः ये सन्ति, चित् चन् प्रयोगयुताः ये शब्दाः सन्ति, अनन्तरं कर्मवाचकाः ये शब्दाः सन्ति, पुस्तकानि, ग्रन्थान्, एतेषां सर्वेषां साहाय्येन वयमत्र अनेकानि वाक्यानि लिखामः। ग्रन्थे उदाहरणं दत्तमस्ति। यथा उमा कञ्चित् श्लोकम् अपठत्। तर्हि उमा इति प्रथमकोष्ठकस्य साहाय्येन, कञ्चित् इति द्वितीयकोष्ठकस्य साहाय्येन, श्लोकम् इति तृतीयकोष्ठकस्य साहाय्येन, अपठत् इति चतुर्थकोष्ठकस्य साहाय्येन वयम् अत्र एकं वाक्यं लिखितवन्तः। एवमेव अस्माभिः अनेकानि वाक्यानि लेखनीयानि वर्तन्ते। तर्हि वयं लिखामः। उमा कानिचन पुस्तकानि अपठत्। उमा कानिचित् पुस्तकानि अपठत्। उमा कांश्चित् ग्रन्थान् अपठत्। उमा कांश्चन ग्रन्थान् अपठत्। उमा काश्चित् पत्रिकाः अपठत्। उमा काश्चन पत्रिकाः अपठत्। उमा काञ्चित् कविताम् अपठत्। उमा किञ्चित् काव्यम् अपठत्। उमा किञ्चन काव्यम् अपठत्। अहं
कानिचन पुस्तकानि अपठम्, अहं कानिचित् पुस्तकानि अपठम्, अहं कांश्चित् ग्रन्थान् अपठम्, अहं कांश्चन ग्रन्थान् अपठम्, अहं काश्चित् पत्रिकाः अपठम्, अहं काश्चन पत्रिकाः अपठम्, अहं कञ्चित् श्लोकम् अपठम्, अहं काञ्चित् कविताम् अपठम्, अहं किञ्चित् काव्यम् अपठम्, अहं किञ्चन काव्यम् अपठम्। प्रियछात्राः, भवन्तः अपि एवं रूपेण अत्र चित् चन् प्रयोगद्वारा बहूनि वाक्यानि रचयितुं शक्नुवन्ति। इदानीम् आगच्छन्तु वयं पञ्चमम् अभ्यासं पठामः। एतस्मिन् अभ्यासे यूयम् आवरणे विद्यमानेषु रूपेषु उचितेन रूपेण रिक्तस्थानं पूरयत। आवरणे रूपाणि दत्तानि वर्तन्ते। प्रत्येकस्मिन् आवरणे त्रीणि रूपाणि दत्तानि वर्तन्ते। यथा प्रथमे आवरणे कानिचन, कश्चन, केचन इति रूपाणि दत्तानि वर्तन्ते। अनन्तरं वाक्यम् अस्ति पूर्वं यत् छात्राः सर्वदा जल्पन्ति। तर्हि छात्राः इति पदस्य अग्रे कोष्ठके आवरणे विद्यमानेषु रूपेषु उचितं रूपं किम् अस्ति, तस्य उचितस्य रूपस्य चयनं कृत्वा अत्र अस्माभिः लेखनीयं भवति। यथा केचन छात्राः सर्वदा जल्पन्ति। एवमेव अग्रे पश्यामः। नाटकस्य सारांशं वद। तर्हि नाटकस्य इति पदे यद्वचनं, या विभक्तिः, यल्लिङ्गं वर्तते तद्देव रूपम् अस्माभिः चेतव्यं वर्तते। यस्मिन् रूपे नाटके यथा नाटकस्य षष्ठी विभक्तिः वर्तते, नाटकम् इति नपुंसकलिङ्गरूपं वर्तते, अनन्तरं नाटकस्य इति एकवचनस्य रूपम् अस्ति। तर्हि कस्यचित् नाटकस्य सारांशं वद। एवमेव तृतीयं वाक्यं पश्यामः। शीघ्रं गच्छ, आपणात् पुस्तकम् आनय। तर्हि शीघ्रं गच्छ, कस्माच्चित् आपणात् पुस्तकम् आनय। एवमेव अभिनेत्र्याः अभिमानिनः तत्र सम्मिलिताः। तर्हि कस्याश्चित् अभिनेत्र्याः अभिमानिनः तत्र सम्मिलिताः। पञ्चमं वाक्यं पश्यामः। विद्यालयेषु चतुराः बालाः पठन्ति। तर्हि केषुचित् विद्यालयेषु चतुराः बालाः पठन्ति। षष्ठं वाक्यं पश्यामः। भारतीयाः वैज्ञानिकाः जगत्प्रसिद्धाः सन्ति। तर्हि भारतीयाः वैज्ञानिकाः, तर्हि केचित् भारतीयाः वैज्ञानिकाः जगत्प्रसिद्धाः सन्ति। सप्तमम् उदाहरणं पश्यामः। प्रधानमन्त्री मन्त्रिभिः सह समालोचयति। तर्हि मन्त्रिभिः इत्युक्ते प्रधानमन्त्री कैश्चित् मन्त्रिभिः सह समालोचयति। एवमेव अष्टमं वाक्यं पश्यामः। माधुरी वित्तकोशे अधिकारिणी अस्ति। तर्हि वित्तकोशे, तर्हि माधुरी कस्मिंश्चित् वित्तकोशे अधिकारिणी अस्ति। एवमेव नवमम् उदाहरणं पश्यामः। राष्ट्राध्यक्षः क्रीडकाय पारितोषिकं प्रददाति। तर्हि राष्ट्राध्यक्षः कस्मैचित् क्रीडकाय पारितोषिकं प्रददाति। अन्तिमम् उदाहरणं पश्यामः। अहं नर्तकीः अभिनन्दामि। तर्हि नर्तकी इति पदस्य स्त्रीलिङ्गपदस्य द्वितीया विभक्तो बहुवचने रूपं भवति नर्तकीः इति। तर्हि कोष्ठके अपि अस्माभिः तादृशमेव रूपं चेतव्यं वर्तते। अतः अहं काश्चित् नर्तकीः अभिनन्दामि। एवं रूपेण पञ्चमम् अभ्यासं वयमत्र पठितवन्तः। इदानीम् इतोपि एकम् अभ्यासम् अत्र पठामः। एतस्मिन् षष्ठे अभ्यासे चित् चन् उपयुज्य न्यूनातिन्यूनं 10 वाक्यानि लिखत। अतः चित् चन् इति पदस्य प्रयोगः करणीयः वर्तते। तर्हि आगच्छन्तु वयं वाक्यानि लिखामः। मम अग्रजः
कदाचित् काशीं गतवान् आसीत्। अहं कांश्चित् बालकान् क्रीडनकानि दास्यामि। गौतममुनिः अहल्यायै कञ्चित् शापं दत्तवान्। अस्माकं गुरुः गतसप्ताहे कानिचित् सुभाषितानि पाठितवान्। पूजा कयाचित् सख्या सह वार्तालापं करोति। सः गुजरातराज्यस्य कस्मिंश्चित् ग्रामे वसति। कुतश्चित् एव दुग्धम् आनयतु। कस्याश्चन पत्रिकायाम् इमां कथां पठितवती। केभ्यश्चित् भिक्षुकेभ्यः मम पितामही वस्त्राणि दत्तवती। कयोश्चित् महिलयोः स्यूतं चौरं गृहीतवान्। एवं रूपेण अस्माभिः एतस्मिन् षष्ठे अभ्यासे चित् चन् इति पदस्य प्रयोगं कृत्वा 10 वाक्यानि रचितानि सन्ति। भवन्तः इतोपि चित् चन् इति पदस्य प्रयोगं कृत्वा वाक्यानि रचयन्तु। इदानीं वयं पाठस्य अन्ते सुभाषितमाध्यमेन अपि वयमत्र चित् चन् युतानां पदानां प्रयोगं पठामः। यूयम् एतानि सुभाषितानि उच्चैः पठत। पर्यन्तो लभ्यते भूमेः समुद्रस्य गिरेरपि न कथञ्चित् महीपस्य चित्तान्तः केनचित् क्वचित्। एतस्मिन् सुभाषिते यः अधिकारस्थितः जनः भवति, राजा भवति, तस्य मनसि किम् अस्ति इति केनापि कथमपि ज्ञातुं न शक्यते इति वर्णितम् अस्ति। यथा पर्यन्तो लभ्यते भूमेः, इयं या भूमिः वर्तते, इयं या पृथ्वी वर्तते, तस्याः भूमेः पर्यन्तो लभ्यते। एतस्याः भूमेः सीमा का इति अस्माभिः द्रष्टुं शक्यते। समुद्रस्य गिरेरपि, समुद्रस्य सीमा का वर्तते, तस्याः अपि ज्ञानं भवति। पर्वतस्यापि सीमा का वर्तते, सा सीमा अपि अस्माभिः ज्ञातुं शक्यते। किन्तु न कथञ्चिन् महीपस्य, महीपस्य इत्युक्ते राज्ञः, परन्तु यः राजा अस्ति तस्य राज्ञः अथवा कस्मिंश्चित् अधिकारे स्थितः यः जनः वर्तते, तस्य अधिकारस्थितस्य जनस्य चित्तान्तः, चित्तं नाम मनः, तस्य मनसि अन्तः नाम तस्य मनसि किम् अस्ति केनचित् क्वचिदपि न ज्ञातुं शक्यते, केनापि कथमपि ज्ञातुं नैव शक्यते इति प्रथमे सुभाषिते वयं पठितवन्तः। अत्र भवन्तः पश्यन्तु, कथञ्चित्, केनचित्, क्वचित् एतानि रूपाणि चित् चन् रूपाणि सन्ति। यथा कथञ्चित् तर्हि चित् इति रूपं वर्तते। केनचित् इत्यत्रापि केन इति प्रश्नवाचकशब्दस्य परं चित् इति प्रयोगः वर्तते, तर्हि अनिश्चितार्थकत्वं बोधयति। क्वचित् इत्यपि क्व इति प्रश्नार्थकः शब्दः, तत्रापि चित् इति पदस्य प्रयोगः। इदानीं द्वितीयं सुभाषितं पठामः। मिथ्यारूपं न सन्दृश्यं केनचित् करहि चित् क्वचित् यथार्थे अवगते सद्यो दुर्गतिस्तस्य जायते। एतत् सुभाषितं वदति यत् मिथ्यारूपं न सन्दृश्यं केनचित् करहि चित् क्वचित् इत्युक्ते केनचित् नाम केनापि जनेन, करहि चित् नाम कदापि, क्वचित् नाम कुत्रापि च स्वीयं रूपम् आच्छाद्य मिथ्यारूपं न दर्शनीयम्। इत्युक्ते अस्माकं वास्तविकं यद् रूपं भवति तदेव रूपं, वास्तविकः यः व्यवहारः भवति सः एव व्यवहारः अस्माभिः सर्वत्र दर्शनीयः। अतः अस्माभिः स्वीयं रूपम् आच्छाद्य मिथ्यारूपं न दर्शनीयम्। किमर्थं न दर्शनीयं? यथार्थे अवगते सद्यो दुर्गतिस्तस्य जायते। यतः यदा तत् मिथ्यारूपम् अन्यैः अवगतं भवति तदा एतस्य जनस्य दुर्गतिः एव भवति।
अतः अस्माकं यादृशः स्वभावः वर्तते, यादृशः व्यवहारः वर्तते, यादृशं रूपं वर्तते, तदेव रूपं दर्शनीयमस्ति, न तु स्वीयं रूपम् आच्छाद्य मिथ्यारूपं दर्शनीयं भवति। अत्रापि मित्राणि भवन्तः पश्यन्तु, केनचित्, कर्हिचित्, क्वचित् इत्यादीनि रूपाणि चित् प्रयुक्तानि वर्तन्ते। एतस्मिन् पाठे यत् वयं चित् चन् इति प्रयोगविषये पठामः, तानि रूपाणि अत्रापि एतस्मिन् सुभाषिते आगतानि वर्तन्ते। इदानीम् इतोपि एकं सुभाषितं पठामः। न कश्चिदपि जानाति किं कस्य श्वो भविष्यति, अतः श्वः करणीयानि कुर्यादद्येव बुद्धिमान्। अत्र कः बुद्धिमान् अस्ति अथवा बुद्धिमान् जनः कथं कार्यं करोति, कदा कार्यं करोति तद्विषये अत्र उक्तं वर्तते यत् न कश्चिदपि जानाति किं कस्य श्वो भविष्यति। श्वः कस्य किं भविष्यति नाम कस्यापि जनस्य श्वः किं भविष्यति इति कोऽपि न जानाति, निश्चयेन कोऽपि न जानाति ईश्वरं विहाय। अतः बुद्धिमान् किं करोति, अतः श्वः करणीयानि, श्वः अतः बुद्धिमान् जनः श्वः यानि कार्याणि करणीयानि वर्तन्ते तानि कार्याणि अद्येव कुर्यात् बुद्धिमान्, सः कार्याणि अद्येव कृत्वा समापयेत्, अतः सः एव बुद्धिमान् भवति। अतः नियतं यत् कार्यं वर्तते नीयते काले करणीयम्, अवश्यं करणीयम्। एवं रूपेण अत्रापि सुभाषिते कश्चित् इति यत् पदं वर्तते तत्पदं चित् इति प्रयुक्तं वर्तते। एवं रूपेण एतस्मिन् पाठे वयं सुभाषितमाध्यमेनापि सुभाषितज्ञानमपि प्राप्तवन्तः, अपि च सुभाषितमाध्यमेन चित् चन् इति पदानां प्रयोगः अपि कथं जातः तं प्रयोगमपि वयं पठितवन्तः। इदानीम् अन्ते एतस्य पाठस्य अन्ते वयम् एकां सूक्तिं पठामः। सूक्तिः एवं वर्तते। असतां संगदोषेण साधवो यान्ति विक्रियाम्। असतां संगदोषेण साधवो यान्ति विक्रियाम्। असतां नाम ये सज्जनाः न भवन्ति, असज्जनाः भवन्ति, तेषाम् असज्जनानां संगदोषेण साधवः ये साधुजनाः भवन्ति, सरलाः जनाः भवन्ति, तेपि यान्ति इत्युक्ते गच्छन्ति। कुत्र गच्छन्ति? विक्रियां। विक्रियां नाम दोषयुत अवस्थां गच्छन्ति। अतः यथा वयं महाभारते पश्यामः यत् पितामहः भीष्मः अत्यन्तं साधुः आसीत्, किन्तु सः दुर्योधनस्य सङ्गं कृतवान्, अतः दुर्योधनः दुष्टः आसीत्। अतः दुष्टस्य दुर्योधनस्य सङ्गकारणेन, असज्जनस्य दुर्योधनस्य सङ्गकारणेन साधुः भीष्मः अपि दोषयुताम् अवस्थां सः प्राप्तवान्, अतः सोऽपि दुष्टः इति स्वीक्रियते। अतः अस्माभिः सङ्गः कस्य करणीयः वर्तते? तर्हि साधूनामेव सङ्गः करणीयः वर्तते, सज्जनानामेव सङ्गः करणीयः वर्तते। यदि असज्जनानां सङ्गः क्रियते तर्हि ये सज्जनाः सन्ति, साधवः सन्ति, तेपि दोषं प्राप्नुवन्ति इति सूक्तिः अत्र अस्माकं जीवनस्य दर्शनमत्र दर्शयति। एवं रूपेण मित्राणि वयमत्र 12 पाठे एकः पापानि कुरुते इति शीर्षके 12 पाठे वयमत्र चित् चन् प्रयोगविषये पठितवन्तः। भवन्तः एतस्य पाठस्य श्रवणं कृतवन्तः, अतः भवतां सर्वेषां कृते धन्यवादः। अस्तु, नमो नमः, धन्यवादः।